श्री शिव विष्णु स्तोत्रम् अच्युतोऽस्मि महादेव तव कारुण्यलीशतः विज्ञान घन एवास्मि शिवोऽस्मि किमतः परम् न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परम् व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते अच्युतोऽस्मि महादेव तव कारुण्यलीशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते अच्युतोऽस्मि महादेव तव कारुण्यलीशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते अच्युतोऽस्मि महादेव तव कारुण्यलीशतः
विज्ञान घन एवास्मि शिवोस्मि किमतः परम न निजं निजवद्भाति अंतःकरण जृंभणात् अंतःकरण नाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोस्मि किमतः परम व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः अन्तरं शिवविष्णोश्च भनागपि न विद्यते अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति
अंतःकरण जृंभणात् अंतःकरण नाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति। अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति। अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर् यथा विष्णुस्तथा शिवः। अन्तरं शिवविष्णोश्च भनागपि न विद्यते। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति। अन्तःकरणजृम्भणात् अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः
संविन्मात्र स्थितश्चाह मजोस्मि किमतः परम व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर् विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिव विष्णोश्च भनागपि न विद्यते। अच्युतोऽस्मि महादेव तव कारुण्यलेशतः। विज्ञानघन एवास्मि शिवोऽस्मि किमतः परं न निजं निजवद्भाति अन्तःकरणजृम्भणात्। अन्तःकरणनाशेन संविन्मात्रस्थितो हरिः संविन्मात्रस्थितश्चाह मजोऽस्मि किमतः परं व्यतिरिक्तं जडं सर्वं स्वप्नवच्च विनश्यति। रुद्रस्य परमो विष्णुर्विष्णोश्च परमः शिवः एक एव द्विधा भूतो लोके चरति नित्यशः। शिवाय विष्णुरूपाय विष्णवे शिवरूपिणे यथान्तरं न पश्यामि तेन तौ दिशतः शिवं। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णोश्च हृदयं शिवः। यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः। यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघवयोस्तथा। यथा शिवस्तथा विष्णुर्यथा विष्णुस्तथा शिवः। अन्तरं शिव विष्णोश्च भनागपि न विद्यते। श्रीशिव विष्णुस्तोत्रं श्रीशिवनारायणार्पणमस्तु। ॐ श्रीशिव विष्णवे नमः।